नमस्कारः। कथां पठाम। अद्य कक्षायाः शीर्षकं दानस्य समग्रता। एकदा श्रीकृष्णः अर्जुनः च विहाराय बहिः आस्ताम्। तदा अर्जुनः अवदत्, यदि भवन्तः अनुमन्यन्ते अहं किञ्चित् पृच्छामि किम्? कृष्णः हसित्वा प्रत्यवदत्, निश्चितं, त्वं सङ्कोचं विना मां किमपि पृच्छतुं शक्नोषि। अर्जुनः उवाच, न अवगच्छामि यत् कर्णः सर्वेभ्यः सर्वाधिकम् उदारः इति किमर्थं मन्यते? कृष्णः प्रत्यवदत्, निश्चितम्, अहं केवलं तव प्रश्नस्य उत्तरं न दास्यामि। त्वं स्वयमेव तं दृष्ट्वा ज्ञातुम् अर्हसि। क्षणमात्रेण श्रीकृष्णः समीपस्थौ पर्वतौ सुवर्णरूपेण परिणमयितवान्। तदनन्तरं कृष्णः अर्जुनं तस्मात् पर्वतात् सुवर्णं समीपस्थग्रामजनेभ्यः वितरितुं निर्देशं दत्तवान्। अर्जुनः सद्यः पर्वतं गत्वा ग्रामजनान् आहूतवान्। ग्रामजनानाम् आगमनकाले सः तान् पङ्क्तिस्थापयित्वा ततः एकैकं सुवर्णं दातुम् आरब्धवान्। ग्रामजनाः तस्य प्रशंसाम् आरब्धवन्तः। सर्वस्तुतिं श्रुत्वा अर्जुनः गर्वम् अनुभवति स्म। अहोरात्रौ 2 दिवसौ क्रमशः अर्जुनः ग्रामजनानां कृते सुवर्णं वितरति स्म। ग्रामजनाः सुवर्णार्थं पङ्क्तिं पुनः पुनः आगच्छन्ति स्म। अर्जुनः श्रान्तः आसीत्। पर्वतात् स्वर्णबिन्दुः अपि न लुप्तः आसीत्। अर्जुनः अतीव श्रान्तः आसीत्। अतः सः श्रीकृष्णस्य समीपं गत्वा अवदत्, अहं श्रान्तः अस्मि। अहम् एतत् कार्यं कर्तुं न शक्नोमि। श्रीकृष्णः स्मितेन प्रत्युवाच, अतिश्रान्तः चेत् विश्रामं कर्तुं शक्नोषि इति। कृष्णः कर्णम् आहूय तं स्वर्णपर्वतेभ्यः ग्रामवासिभ्यः स्वर्णं वितरितुम् आदेशं दत्तवान्। कर्णः तत्क्षणमेव ग्रामवासिभ्यः स्वर्णं वितरितुं निर्गतवान्। सः सर्वान् ग्रामवासिनः आहूय उक्तवान् यत् एतत् स्वर्णं भवतां सर्वेषाम् अस्ति। भवन्तः स्वस्य आवश्यकतानुसारं गृह्णीयुः इत्युक्त्वा कर्णः प्रस्थितवान्। अर्जुनः आश्चर्यतः भ्रान्तः च अभवत्। कृष्णः अर्जुनं प्रति उवाच, यदा त्वं स्वर्णं वितरणाय प्रार्थितः तदा त्वं प्रत्येकस्य ग्रामवासिनः स्वर्णस्य आवश्यकतां निर्णयं कुर्वन् आसीः। त्वं तद् दानम् इति ज्ञात्वा एव कृतवान्। किन्तु कर्णः केवलं सर्वं स्वर्णं दत्त्वा प्रस्थितवान्। सः जनानां प्रशंसां वा उत्साहवर्धनं प्रतीक्षितुम् अपि न इच्छति स्म। तस्य विषये जनाः किं वदिष्यन्ति इति सः न चिन्तितवान्।
एतत् बोधितस्य पुरुषस्य लक्षणम् इति।